सर्वेभ्यः अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति उपपदसमासः इति। सः विषयः अनुवर्तते। गतवर्गे अस्माभिः वदः सुपि क्यप्च इति सूत्रं दृष्टं। तत्र सुबन्ते उपपदे अनुपसर्गे वदुधातुतः क्यप् प्रत्ययः भवति, चकारग्रहणेन यत् प्रत्ययः अपि भवति। तत्र ब्रह्मोद्यं, ब्रह्मवद्यं, सत्योद्यं, सत्यवद्यम् इति रूपाणि। भुवो भावे इति अग्रिमं सूत्रं। सुबन्ते उपपदे अनुपसर्गे भावे भूधातुतः क्यप् प्रत्ययः ब्रह्मभूयं, देवभूयम् इति। हनस्त च इत्यनेन तत्र पुनः अनुपसर्गे सुबन्ते उपपदे भावे हन् धातुतः क्यप् प्रत्ययः भवति, तकारः अन्तादेशः च भवति। अतः ब्रह्महत्या, अश्वहत्या इति स्त्रीलिङ्गपदानि जातानि। तदनन्तरं निपातनम् इति अग्रिमसूत्रं। निपातनं राजसूय सूर्य मृषोद्यरुच्य कुप्य कृष्टपच्या व्यत्याः। तत्र राजसूयः इति समस्तपदम्, अनन्तरं मृषोद्यः, कृष्टपच्यः इति समस्तपदानि सर्वाणि निपातितानि। तदनन्तरं पदास्वैरी बाह्यापक्ष्येषु च इति अस्ति। पदे अस्वैरी, अनन्तरं बाह्य पक्ष्य इत्येतेषु अर्थेषु ग्रहधातुतः क्यप् प्रत्ययः भवति। तत्र पदे स्थानम् इत्यस्मिन् अर्थे प्रगृह्यम् इति समस्तपदं। प्रगृह्यं पदं, प्रगृह्यम्, अनन्तरम् अवगृह्यम् इति एतत् सर्वं पदे इत्यस्मिन् अर्थे। अस्वैरी इत्युक्ते परतन्त्रः, गृह्यकाः, समस्तपदं नास्ति, गृह्यकाः शुकाः, शुकाः परतन्त्राः इति। बाह्यायाम् इत्यत्र ग्रामगृह्या सेना इत्युक्ते ग्रामात् बहिः वर्तते सेना। बाह्यायां ग्रामगृह्या, नगरगृह्या, नगरात् बहिः सेना। पक्ष्यः इत्युक्ते वसुदेवगृह्याः इत्युक्ते वसुदेवस्य पक्षे, अर्जुनगृह्याः इत्युक्ते अर्जुनस्य पक्षे इति तत् सूत्रं। सर्वत्र क्यप् प्रत्ययः। अनन्तरम् इदानीम् अग्रिमसूत्रम् अस्माभिः द्रष्टव्यं। तत्र किम् अनिमा भगिनी पठति वा? आं भगिनि। अमावस्य अमावस्यदन्यतरस्याम् अमाशब्दः सहार्थे वर्तते। तस्मिन्नुपपदे वसेर्धातोः कालेऽधिकरणे ण्यत् प्रत्ययो भवति। तत्र अन्यतरस्यां वृद्ध्यभावो निपात्यते। सः वसतः अस्मिन् काले सूर्यचन्द्रमसौ इति अमावास्या अपि च अमावस्या इति। एकदेशविकृतस्य अनन्यत्वात् अमावास्याया वा इत्यत्र इति सूत्रमस्ति। इत्यत्र अमावस्या शब्दस्यापि ग्रहणं भवति। अम इति शब्दः, अमाशब्दः सः इति अर्थे अस्ति इति उक्तम्। अतः यदा चन्द्रमसौ इति किम्? सूर्यचन्द्रौ इति पदमपि अस्ति। चन्द्रमा इति शब्दः अस्ति खलु, चन्द्रमा, तत् चन्द्रमस् इति शब्दात् वर्तते। सूर्यः चन्द्रः उभयमपि अस्ति इति अस्मिन् काले सः वर्तते इति। अस्मिन् काले अमावास्या अमावस्या इति शब्दस्य कथं तत् रूपम् अभवत् इति उक्तमस्ति। अतः वस् धातोः सह, वस् धातुना सह एव
प्रत्ययः कल्प्यते ण्यत् इति प्रत्ययः काले अधिकरणे इत्यर्थे कस्मिन् उपपदे अमा शब्दः अमा शब्दः अस्ति तदनन्तरम् इत्युक्ते सूर्यः चन्द्रः उभयौ मिलित्वा अस्ति इति तस्मिन् काले तस्मिन् काले वर्तते इति दर्शनार्थम् अस्ति अतः अमा इति शब्दः सहार्थे अस्ति अतः अमा इति उपपदं तदनन्तरं वस् धातोः ण्यत् प्रत्ययः इति भवति तत् कालं दर्शयति काले अधिकरणे इति अर्थे अस्ति अतः अमा शब्दे उपपदे अमावस्या अमावास्या इति अपि अस्ति द्वितीयं तत्र अमावास्याया वा इति सूत्रमस्ति चतुर्थाध्याये न न न इत्युक्ते न तत्र किमस्ति तत्र अन्यतरस्यां वृद्धि अभावः निपात्यते इत्युक्ते अस्तु आमाम् तर्हि तत्र वस्या इति एव भवति किल वास्या इति भवति ण्यत् इति नकारः इत्संज्ञकः अस्ति अतः वास्या इति भवति अन्यतरस्यां तत् इत्युक्ते अन्यः शब्दः अपि अस्ति तत् वृद्धि अभावः भवति अमावस्या इति तत् कथं प्राप्तम् इत्युक्ते अन्यत् सूत्रमस्ति तदेव अस्ति किल भगिनी चतुर्थाध्याये तृतीयपादे 30तमं सूत्रं तत्र अमावास्याया वा इति उक्तमस्ति अतः वृद्धि अभावः एकः शब्दः अपि अस्ति अमावस्या इति शब्दः आमामां तत्र सूत्रमेव प्रमाणम् अत्र अन्यतरस्याम् इति उक्तं खलु अतः एकस्मिन् पक्षे अमावास्या अन्यस्मिन् पक्षे अमावस्या इति द्वयमपि साधु उभयत्र विकृतिस्य अनन्यत्वात् इत्युक्ते भवती यत् पूर्वम् उक्तं भवत्या यत् पूर्वम् उक्तं तत् 5 अङ्गुल्यः सन्ति एकं गच्छति शुनकस्य पुच्छः गच्छति चेदपि सः शुनकः एव इति अस्ति खलु तत्र एकदेशविकृतं न अन्यवत् एकदेशे विकृतः जातः चेदपि सः न अन्यवत् इत्युक्ते मूले शुनकः अस्ति इदानीम् एकदेशे विकृतः जातः तदानीमपि सः अन्यः नास्ति सः शुनकः एव इदानीमपि शुनकः एव ओके तत्र अमावास्यायाः वा इति सूत्रे तत्र विकल्पेन अमावस्य इत्यपि शब्दः अस्ति तत्र तस्मिन् सूत्रे अतः अत्रापि विकल्पेन द्वयमपि भवति यद्यपि तत्र सूत्रे तु अमावस्यत् अन्यतरस्याम् इति उक्तम् अमावस्यत् इति उक्तं खलु किमुक्तम् अमावस्यत् इति उक्तं वा किमुक्तम् अमावस्यत् अमावस्यत् अन्यतरस्याम् इति उक्तम् अमावस्यत् इति अमावस्यत् इति वस्तुतः प्रथमविभक्तौ एव अस्ति अमावस्यत् अमावस्यत् अन्यतरस्याम् तत् कथं भवति अमावस्या इति एव आगच्छति अमावस्या इति एव अस्ति तत्र तकारः इत्युक्ते तत्र केवलं तत्र किमस्ति वैदिकरूपात् अमावस्यत् इति तत्र उक्तमस्ति तकारः तु अस्माकं कृते नास्ति तकारः केवलं सङ्केतः कुत्र अवदातव्यम् इति कृत्वा तत्र उच्चारणं कुत्र अवदातव्यम् उच्चारणे इति कृत्वा तत्र तकारस्य ग्रहणं कृतं परन्तु अत्र तु अमावस्य अन्यतरस्यां तर्हि अमाशब्द उपपदरूपेण वर्तते चेत् वसुधातुतः ण्यत् प्रत्ययः भवति ण्यत् प्रत्ययः भवति चेत् अत उपधायाः इत्यनेन उपधायाः वृद्धिः भवति अमावास्य
इति रूपं लभ्यते। अन्यतरस्याम् इति उक्तं, तर्हि अन्यतरस्यां किं भवति इति चेत् वृद्धि अभावः भवति। तत्र किं प्रमाणम् इति चेत् अन्यत् सूत्रमस्ति, अमावास्यायाः वा इति अस्ति, तद् सूत्रमेव तत्र प्रमाणं, यत्र वैकल्पिकरूपं वृद्धि अभावः भवति विकल्पेन। तस्मिन् सूत्रे अमावस्य शब्दस्य अपि ग्रहणं कृतम्, अमावास्यायाः वा इत्यत्र अमावस्य इति शब्दस्य अपि ग्रहणं कृतं, तत्र वृद्धि अभावः अपि प्रदर्शितः, तदाधारीकृत्य अत्रापि विकल्पेन तदेव भवति, अमावास्या अमावस्य। ओके, अग्रे गच्छामः, सरलमेव। धन्यवादः। ओके, इदानीम् अग्रिमं सूत्रं किं लक्ष्मीभगिनी पठति वा? विजयलक्ष्मीभगिनी। माम् उक्तवती वा भगिनि? आमाम्। ओ अस्तु, लक्ष्मी भगिनी इति उक्तवती खलु? भवती एव लक्ष्मी। विजयलक्ष्मी, लक्ष्मीः। आतोनुपसर्गे कः? आकारान्तेभ्यो धातुभ्यः उपसर्ग उपपदे क प्रत्ययो भवति, नस्य अपवादः। श्यावद्यधाश्रु संस्रवती नवसा वह्रुलिहश्लिश्वश्च इत्यस्य अपवादः। प्रस्थः इत्युक्ते वेट और volumetric measure. Suglah, one who gets exhausted or dejected very easily, deeply. Sumlah, that which withers or fades away completely. आतोनुपसर्गे कः इति सूत्रम् आकारान्तधातुः, आकारान्तधातुतः क प्रत्ययः विधीयते। अनुपसर्गे, अतः पुनः अनुपसर्गस्य अत्र प्रसक्तिः अस्ति। तर्हि उपसर्गे उपपदे इति किमर्थं लिखितमस्ति भगिनी अत्र? अनुपसर्गे इति सूत्रे अस्ति खलु? ओके ओके, इत्युक्ते किं वदति इत्युक्ते आतोनु अनुपसर्गे इति वदति वा? आतोनुपसर्गे, एकक्षणम्। आतोनु भगिनी 136 सूत्रम् आतश्चोपसर्गे न अनु इति तत्र मुद्रा क्षम्यतां, तदेव अहं पश्यामि। आतश्चोपसर्गे, आतश्चोपसर्गे, सत्यम्, आतश्च, अतः तत् अनुपसर्गे इति न आयाति। अहं समीकरोमि, करिष्यामि। धन्यवादः भगिनी। लक्ष्मी भगिनी, विजयलक्ष्मी भगिनी धन्यवादः, उषा भगिनी धन्यवादः। तत्र लेखने अत्र सूत्रम् अस्ति आतश्च उपसर्गे, आतश्चोपसर्गे कः? आकारान्तधातुभ्यः कप्रत्ययः विधीयते। कदा विधीयते? उपसर्ग उपपदे भवति चेत्। उदाहरणानि दत्तमस्ति अत्र, दत्तानि सन्ति। स्थ इति धातु, स्था धातु, स्था धातुतः प्र इति उपसर्ग उपपदं, प्रस्थः इति उपपदसमासः। अपि च सुग्लः, अत्र ग्लानि इति वा भगिनी? ग्ला, ग्ला इति धातु खलु? ग्ला, ग्लानि, ग्ला आकारान्तधातुः। स्था ग्ला म्ला,
स्था ग्ला म्ला। अतः सु इति उपसर्ग उपपदं तस्य योगे कप् प्रत्ययः विधीयते, सुग्लः इति रूपं सिद्ध्यति समस्तपदम् उपपदसमस्तपदम्। अपि च म्ला इति धातुतः सु इति उपसर्ग उपपदे सति कप् प्रत्ययः विधीयते, सुम्लः इति समस्तपदम्। तस्य अर्थः कः इत्यपि पठतु। प्रस्थ इत्युक्ते वेट् और् वाल्यूमेट्रिक् मेजर्। स्क्रीन् रिफ्रेश् करोतु भगिनी, मया किञ्चित् परिवर्तितं, स्क्रीन् रिफ्रेश् करोतु। अहमपि करोमि एकवारम्। आतश्चोपसर्गे अत्र प्रस्थः इति अकारान्तेभ्यः धातुभ्यः उपसर्ग उपपदे क प्रत्ययः भवति, नस्य अपवादः दीर्घसूत्रमस्ति पुनः पठनमिति नास्ति, तत् त्यजतु, सूत्रं त्यजतु। अपवादः अत्र प्रस्थः इति आकारान्तधातु स्था धातुतः प्र इति उपसर्ग उपपदं यदा युज्यते तदा क प्रत्ययः विधीयते। प्रस्थः इति समस्तपदम् अर्थः अस्ति पर्वतस्य उपरि यः समतलः वा समभागः भवति सः प्रस्थः इति उच्यते, अथवा परिमाणविशेषः इत्युक्ते वेट्। अपि च ग्ला इति धातुतः सु इति उपपदे सति कस्यापि बहु ध्वनिः आयाति। अस्तु, सु इति उपपदे सति क प्रत्ययः विधीयते, सुग्लः इति रूपं सिद्ध्यति, अर्थः भवति श्रान्तः, one who gets exhausted or dejected very easily deeply। अपि च म्ला इति धातुतः सु इति उपपदे सति क प्रत्ययः विधीयते, शुष्कः। सुम्लः इत्यस्य अर्थः भवति शुष्कः, that which withers or fades away completely। अग्रे पठामि वा भगिनी? बहु समीचीनं भगिनी, धन्यवादः, सम्यक् अस्ति। तर्हि अत्र आकारान्तेभ्यः धातुभ्यः उपसर्गः उपपदरूपेण वर्तते, उपसर्गः उपपदरूपेण वर्तते, तदानीम् आकारान्तेभ्यः धातुभ्यः कप् प्रत्ययः भवति। अत्र प्र सु इति उपसर्गः, तर्हि आकारान्तधातुः, तस्मात् कप् प्रत्ययः भवति। प्रस्थः, सुग्लः, स्म्लः, सुम्लः। तातश्च उपसर्गे, उपसर्गे इति सप्तमी विभक्तिः अस्ति खलु, तस्य अर्थः कः? सप्तमीस्थम् उपसर्गे इति अस्ति खलु, अतः उपसर्ग इत्यस्य उपपदसमासः उपपदसंज्ञा भवति इति अर्थः। अपि च सूत्रं विस्मृतवती भगिनी, सप्तमीस्थम् उपपदं सप्तमीस्थम्, तत्र उपपदं सप्तमीस्थम्, अतः सप्तमी विभक्त्यां यत् अस्ति तस्य उपपदसंज्ञा भवति इति अर्थः। समीचीनं। तर्हि इदानीं ततः अग्रे वयं गच्छामः। अग्रिमभागः तत्र बहु दीर्घः भागः, अतः विभागद्वयं कुर्मः। एकः भागः उषा भगिनी पठति, अन्यः भागः शोभा भगिनी पठति। प्रथमः भागः शोभा भगिनी पठतु। सूत्रम्। आं भगिनि, तत्र अस्तु, सूत्रमस्ति प्राघ्राद्मा धेट् दृशः शः इति सूत्रं। तत्र पादिभ्यः पा घ्रा ध्मा धेट् दृश् धातुभ्यः उपसर्गे उपपदे श प्रत्ययो भवति।
इति इत्युक्ते तत्र पादिभ्यः पा इति धातुः घ्रा अपि च ध्मा धातुः धेट् धातुः दृश् धातुः एतेभ्यः उपसर्गे उपपदे तत्रापि उपसर्गः उपपदं भवति तदा श प्रत्ययः भवति। प्रथमं तत्र उत् उपसर्गः इति श्रेष्ठताम् आधिक्यं प्रकर्षं वा दर्शयति इति इत्युक्ते एक्सलेण्ट् एक्सेसिव् ग्रेट् वोरेशियस् इति अर्थे उत् इति उपसर्गः एतेषाम् अर्थे भवति। वि इति उपसर्गः वैशिष्ट्यं भिन्नतां वा दर्शयति। तत्र वैशिष्ट्यम् अथवा भिन्नतां वि इति उपसर्गेण दर्श्यते इत्युक्ते डिस्टिङ्क्ट् स्पेशलैस्ड् यूनिक् इति। उत् पिबः इति यः अतिमात्रं पिबति one who drinks excessively इति तत्र उत् पिबः इत्यस्य उत् उपसर्गस्य रूपं कथं भवति एतेन सूत्रेण इत्युक्ते उत्पिबः इति भवति अतिमात्रं पिबति इति। विपिबः इत्युक्ते यः विशिष्टप्रकारेण पिबति डिस्टिङ्क्ट् ड्रिङ्कर् इति। पुनः अग्रे उत् एव उत् जिग्रः यः श्रेष्ठतया आघ्राणं करोति। उत् जिग्रः इति मा वदतु, पुनः वदतु। उज्जिग्रः तत्रापि उत् इति उपसर्गः यः इत्युक्ते आघ्राणं श्रेष्ठतया करोति इति। तत्र पर्फ्यूम्स् सन्ति खलु भगिनी तत्र प्रायशः। विजिग्रः यः विशेषप्रकारेण जिघ्रति डिस्टिङ्क्ट् स्मेलर्। उद्घमः यः प्रकर्षेण क्षम्यताम् उद्धमः यः प्रकर्षेण धमति अ ग्रेट् ब्लोवर्। विधमः यः विशिष्टप्रकारेण धमति। वदतु भगिनि। तर्हि सूत्रमस्ति पाघ्रात् मा धेट् दृशः शः इति। एतेषां धातूनां पाघ्रात् मा धेट् दृश् एतेषां धातूनां धातुभ्यः उपसर्गे उपपदे यत्र उपसर्गः उपपदं भवति तत्र पुनः एकक्षणं भगिनि तत्रोपपदं सप्तमीस्थम् इति सूत्रेण उपपदसंज्ञा विधीयते। तर्हि अत्र उत् प्रथमम् उत् इति उपसर्गः स्वीकृतः। तत्र उत् इत्यस्य अर्थः अस्ति श्रेष्ठतां तस्य प्रयोगः श्रेष्ठताम् आधिक्यं प्रकर्षं वा दर्शयति इति अर्थे स्वीकृतं। तर्हि तत्र अग्रे गत्वा तत्र उत्पिबः इति भवति उत् जिग्रः उज्जिग्रः इति भवति। अपि च उद्धयः इति तत्र न पठितं मया खलु पठितवती वा भगिनी? उद्धयः इत्युक्ते न विधमः पर्यन्तमेव खलु। उत् तर्हि तत्र उत् इत्यस्य उत्पिबः उज्जिग्रः उद्धमः इति पदानि भवन्ति। अपि च तत्र अग्रे अधोभागे अस्ति न पठितं मया इदानीं तत्र पठामि भगिनि। पादिभ्यः धातुभ्यः इति तत्र अपि च श इति प्रत्ययः विधीयते उपसर्गे उपपदे यत्र उपसर्गः उपपदं भवति। उत् तत्र रूपाणि भवन्ति उत् पिबः विपिबः उज्जिग्रः विजिग्रः उद्धमः विधमः उद्धयः विधयः इति उत् पश्यति अग्रे आगच्छति। तर्हि तत्र अपि च वि इति उपसर्गं स्वीकृत्य विपिबः विशिष्टप्रकारेण पिबति इति। विजिग्रः विशिष्टप्रकारेण जिघ्रति। विधमः विशिष्टप्रकारेण धमति इति। अपि च उद्धयः इति अति
मात्रं प्रकर्षेण चूषति इति चूषति अस्तु क्याल्स् ड्रिङ्किङ्ग् मिल्क् वरेशियस्लि इति चूषति नाम सकिङ्ग् आम् हा तर्हि विधयः इति विशेषप्रकारेण चूषति तत्रापि तर्हि उद्धयः विधयः इति पदानि भवन्ति सम्यक् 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 इति अस्ति तत्र उत् उपसर्गः उपपदरूपेण वर्तते अत्र धातवः सन्ति पाग्राद्माद्धेट् दृशः पिब इत्यत्र उत्पिबः विपिबः इत्यत्र पाधातुः उत् उपसर्ग उपपदं पाधातुतः शप्रत्ययः उत्पिबः विपिबः अनन्तरम् उज्जिग्रः विजिग्रः उद्धमः विदमः अत्र उत्पिबः विपिबः इत्यत्र धातुतः शप्रत्ययः भवति परन्तु तत्र गुणः न जातः पिबः इत्यत्र गुणः न जातः इत्युक्ते पाधातुः वर्तते तत्र वस्तुतः पाधातुः वर्तते तर्हि किमस्ति तत्र अन्यत् सूत्रमस्ति खलु पाग्राद्मा पाग्राद्मास्ता मान् दान् दृशः अर्ति सर्ति शद सदाम् तत्र पिब जिग्र धम तिष्ठ इत्यादयः आदेशाः भवन्ति तत्रापि शितिपरे एते आदेशाः भवन्ति अतः अत्र कः आदेशः पाधातोः स्थाने कः आदेशः इत्युक्ते पिब इति आदेशः अकारः पिब अतः अत्र उपधायाम् इक्वर्णः नास्ति पिब उपधायां बकारः अस्ति अतः अत्र गुणः न जातः उत्पिबः विपिबः उत्पिब योगः च प्रत्ययः अ इति अवशिष्यते उत्पिब योगः अतो गुणे इत्यनेन उत्पिब इति भवति न तु उत्पिबः इति भवति न तु उत्पिबाः ओके जिग्र इत्यत्रापि ग्रा धातोः स्थाने जिग्र इति आदेशः ध्मा धातोः स्थाने धम इति आदेशः खलु अनन्तरं दृश् धातोः स्थाने पश्य इति आदेशः पाग्राद्मास्तामान् दान् दृशि अर्तिसर्ति सदसदां पिबजिग्र दम तिष्ठ मन यच्च पश्य इति अस्ति तत्र धेट् इति धातुः अस्ति खलु धेट् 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 धातोः स्थाने धय इति आदेशः केनचित् सूत्रेण भवति वा अत्र केनचित् सूत्रेण धेट् धातोः स्थाने धेट् हा नो धेट् इत्यत्र धेट् तत्र एचोयवायवः तावदेव धेट् इत्यत्र आदेशः नास्ति धे उत् योगः धे योगः धे इत्यत्र एचोयवायवः इत्यनेन धय उद्धय इति भवति उत् इत्यत्र तकारस्य दकारः जलां जषन्ते इति उद्धयः विदयः इति ओके इत्युक्ते अत्र अन्यस्य सूत्रस्य स्मरणम् अपेक्षितमस्ति पाग्राद्मा इति सूत्रं तत्र शितिपरे इति अस्ति अतः सामान्यतया कृदन्तप्रकरणे पिब इति आदेशः न दृश्यते यथा तत्र पायोगः तव्यत् पातव्यं पानीयं पीतः इति एवं रूपाणि भवन्ति कथं तत्र पिब इति अस्ति रूपम् इति चेत् संशयः भवेत् कथं पिबति इति रूपं लटि एव भवति अत्र कथं पिब इत्युक्ते तत्र यत् सूत्रं पूर्वं पठितं पिबति इत्यत्र समानसूत्रम् अत्रापि कार्यं करोति शितिपरे अस्तु अस्तु इदानीं किञ्चित् सूत्रं
बकारे आगच्छति न श्रूयते अग्रे गच्छामः तत्र न भगिनि किं सूत्रं बकारः किञ्चित् पार्श्वे आगत्य वदतु भगिनि कुत्रचित् दूरम् अस्ति भवति पार्श्वे अस्मि इदानीमेव अस्ति वदतु बकारः किं सूत्रेण आगच्छति कुत्र अस्ति बकारः पिबति मया इदानीम् उक्तं खलु तत्र आदेशः भवति पिब इति आदेशः भवति इति उक्तं खलु सूत्रमपि उक्तं तत्र 7387 इति सूत्रं 7378 इति सूत्रम् अस्तु भगिनि अग्रे उषा भगिनी अग्रे अस्तु भगिनि उत्पश्यः पाग्राद्मा धेट् दृशः शः इति सूत्रं दृश् धातोः कृते पश्य इति पश् आदेशः भवति पश्य आदेशः भवति उद् योगः दृश् उद् इति उपपदे उपसर्गे उपपदे अस्ति इत्यनेन दृश् धातोः श प्रत्ययः तथा उत् पश्यः इति भवति वयः श्रेष्ठतव्या अथवा अतिशयेन पश्यति an excellent observer वयः is what begin श्रेष्ठतव्या अतिशयेन ओके पश्यति इति वयः इत्युक्ते किम् अत्र वयः इति न भगिनि यः इति भवति वकारः दोषेण आगतः यः श्रेष्ठतव्या अथवा अतिशयेन पश्यति अस्तु एक्सलेण्ट् अब्सर्वर् विपश्यः अपि यः विशिष्ट सूक्ष्म भिन्न दृष्ट्या पश्यति ए स्पेशलाइज्ड सीयर इति विपश्यः वि इति उपसर्ग अनन्तरं दृश् धातु श प्रत्यय विपश्यः इति भवति उपपदसमास अत्र उपसर्गे इति केचित् अनुवर्तयन्ति उपसर्गः सम्यक्तया पठतु उपसर्गः इति केचित् न अनुवर्तयन्ति उपसर्गः इति केचित् न अनुवर्तयन्ति अत्र उपसर्गः अनिवार्यः नास्ति इति दृश्यते उपसर्गः अनिवार्यः नास्ति इति दृश्यते उपसर्गः इत्युक्ते एकक्षणं भगिनि इत्युक्ते अत्र सूत्रे अस्माभिः किं दृष्टम् उपसर्गे उपपदे इति अत्र उक्तमस्ति खलु उपसर्गे इति अनुवर्तते इति पूर्वम् उक्तम् अतः तत्र उत्पिबः विपिबः उज्जिग्रः इत्यादिकम् अस्ति इति केचन वैयाकरणाः अन्ये केचित् किं वदन्ति इत्युक्ते अत्र उपपदे इति अनुवर्तनं नास्ति इति वदन्ति उपपदे इत्यस्य अनुवृत्तिः नास्ति इति वदन्ति तदानीमपि केवलं धातुतः अपि श प्रत्ययः भवति तत्र तु उपपदसमासः एव नास्ति अस्तु भगिनि सो अत्र उपसर्गः अनिवार्यः नास्ति इति दृश्यते अस्तु ग्रन्थकारेण स्पष्टीकृतं यत् अत्र उपसर्गः अनिवार्यः नास्ति अतः केवलः धातुतः अपि श इति प्रत्ययः भवति अत्र छान्दोग्योपनिषदः प्रमाणम् अस्ति पश्यति इति पश्यः he who sees छान्दोग्योपनिषत् दृश्योगः श पश्यः दृश्योगः श पश्यः इति भवति सो पश्यति इति पश्यः सो देन् विपश्यः उत्पश्यः इति नास्ति पश्यः एव भवति पश्यति इति पश्यः अस्तु अस्तु जिग्रतेः संज्ञायां प्रतिषेधो वक्तव्यः एतावता उक्तं वा भवत्या उपसर्गः इति न आवश्यकम् इति केचन वैयाकरणाः वदन्ति तत्र उपसर्गः नास्ति इति चेत् ग्रन्थकारेण तत् स्पष्टीकृतम् उपसर्गः नास्ति चेत् अपि श इति प्रत्ययः भवति धातोः कृते तदा दृश् धातु योगः श इति प्रत्ययः पश्यः इति रूपं सिद्ध्यति
अत्र प्रमाणमपि अस्ति छान्दोग्योपनिषतः प्रमाणमपि अस्ति पश्यति इति पश्यः इति छान्दोग्योपनिषत् मन्त्रम् अत्र अस्ति ऐ गेस् सो पश्यः इति अस्ति पश्यति इति पश्यः तथा उपसर्गरहितः उपपदे उपसर्गे रहितः पश्यः इति रूपं सिद्ध्यति इति केचन वैयाकरणाः अनुवर्तयन्ते केचन वैयाकरणाः वदति अस्तु अग्रे जिग्रतेः संज्ञायां प्रतिषेधो वक्तव्यः व्याघ्रः वियोगः आयोगः घ्रायोगः घञ् अथवा ख प्रत्ययः अस्ति अत्र श प्रत्ययः न भवति एतत् वक्तव्यं जिग्रतेः संज्ञायां प्रतिषेधो वक्तव्यः सो जिग्रतेः संज्ञायां वयं पूर्वं दृष्टवन्तः व्याघ्रशब्दः व्याघ्रः कृते श प्रत्ययः न भवति ख अथवा घञ् प्रत्ययः भवति घ्रा इति धातुतः आ इति उपसर्ग प्रथमम् आ इति उपसर्ग उपपदे सति ऐ गेस् ग्रायोगः घञ् ग्रह भवति वाट् इस् दट् आतोलोप इति च ऐ गेस् आतोलोप इति च अपि च ख प्रत्यय अथवा घञ् वृद्धि नास्ति वा आयोगः ग्रायोगः क देन् आयोगः ग्र भवति आग्र अनन्तरं वियोगेन व्याघ्रः इति सिद्ध्यति अत्र श प्रत्ययः न भवति ओके किमर्थं तथा उक्तं सूत्रे पाग्राद्मादेट् दृश्यः इत्येव उक्तं खलु भगिनि जिग्रते संज्ञायां प्रतिषेधो वक्तव्यः अस्तु किमर्थं अत्र न भवति श प्रत्ययः न भवति श प्रत्ययः न भवति सूत्रे भवेत् खलु भवेत् न बट् सूत्रे एतत् धातु पाग्रा अस्तु ग्रा धातु अस्ति पाग्रा श प्रत्ययः भवेत् परन्तु विआग्र सो उपपदा नास्ति वा उपपदे नास्ति अस्ति खलु आयोगः ग्र सो घञ् अथवा क एव प्रत्ययः भवति श प्रत्ययः न भवति किमर्थम् अग्रे उक्तं वा ऐ डोण्ट् नो बट् न अत्र एव उक्तम् अत्र एव तत् चिन्तयतु वियोगः आयोगः घ्रा इति आकारान्तधातु ओके न प्रक्रियायाः विषये चिन्तनं मा करोतु न प्रक्रिया भगिनि आ इति उपसर्ग उपपद देन् घ्रा धातु अपि सूत्रे दत्तं देन् श प्रत्ययः भवेत् परन्तु पूर्वसूत्रात् ख प्रत्ययः आगच्छति वा संथिङ्ग् लैक् देट् न किमर्थमिति न उक्तं भवत्या आम् भगिनि अन्य कोऽपि वदतु कनिष्ठरूपं सिद्ध्यति वा तत्र वार्तिकमस्ति खलु जिघ्रतेः संज्ञायां प्रतिषेधो संज्ञायाम् अस्ति खलु संज्ञायां व्याघ्रः इति संज्ञा अस्ति जिघ्रतेः संज्ञायाम् अस्तु जिघ्रतेः संज्ञायां प्रतिषेधो वक्तव्यः तथा देन् श प्रत्ययः न भवति अत्र संज्ञायां वर्तते इति कृत्वा न भवति अन्यथा तु भवति एव अन्यथा तु भवति अत्र किमस्ति व्यापश्यः किमपि भवेत् व्यापश्यः इति भवेत् परन्तु तत्र श प्रत्ययः न भवति यतोहि अत्र संज्ञायां वर्तते संज्ञायाम् अस्ति चेत् न भवति पश्य किमर्थं भगिनि घ्रा धातु अस्ति खलु क्षम्यतां घ्रा इत्यस्य किं कः आदेशः क्षम्यतां जिग्र व्याजिग्र इति किमपि भवेत् व्याजिग्र व्याजिग्र इति भवेत् व्याजिग्रः इति भवेत् परन्तु तथा नास्ति यतोहि अत्र संज्ञायाम् अस्ति अस्तु
अस्तु अस्तु भगिनि अत्र व्याघ्रः इति एका संज्ञा ओके अस्ति पशोः नाम अस्ति संज्ञा अस्ति अतः जिघ्रतेः संज्ञायां प्रतिषेधो वक्तव्यः इति अत्र दत्तम् ओके ऐ वास् गोइङ्ग् टु रीड् ओके इति अत्र ओके इति वार्तिकेन अत्र श इति प्रत्ययस्य निषेधः भवति तस्य स्थाने ख प्रत्ययः भूत्वा व्याघ्रः इति रूपं सिद्ध्यति अस्तु भगिनि अस्तु अस्तु समीचीनं धन्यवादः सम्यक् अस्ति धन्यवादः अस्तु अत्र कोऽपि प्रश्नः अस्ति वा अरुणा भगिनी अवगतं वा भवत्या अत्र किम् उक्तम् अत्र जिघ्रधातु विषये सामान्यतया शा प्रत्यय विधीयते जिघ्रधातु न ग्राधातुः ग्राधातु संज्ञा अस्ति चेत् शप्रत्ययः न भवति केवलं गै वा का प्रत्ययः भवति वार्तिकमस्ति जिघ्रतेः संज्ञायां प्रतिषेधो वक्तव्यः इति वार्तिकेन स्वप्रत्ययः न भवति समीचीनं व्याघ्रः इति संज्ञायामस्ति अस्तु सम्यक् अस्ति अस्तु तर्हि भवती एव अग्रिमं पठतु अग्रिमं सूत्रमस्ति कर्मण्यन् कर्मण्यन् इति सूत्रं तत्र त्रिविधं कर्म इति ततः आरभ्य पठतु त्रिविधं कर्म क्षम्यतां निवर्त्य विकार्य प्राप्यं च इति निवर्त्य कर्म यदा कयाचित् क्रिया किमपि नवीनं वस्तु उत्पद्यते तस्य अस्तित्वं पूर्वं नास्ति तत् निवर्त्यं कर्म कथ्यते अत्र प्रकृतिविकृतिभावः स्पष्टः न भवति केवलं नूतननिर्माणं मुख्यं भवति अत्र क्रियाया पूर्वम् अविद्यमानः कुम्भः घटः सर्वदा नवीनरूपेण निष्पाद्यते अतः कुम्भः निर्वर्त्यं कर्म अस्ति प्रयत्नं करोमि निर्वर्त्यमित्येव अस्ति नाम निर्वर्त्यं द्विविधं कर्म अस्ति तदत्र एकमस्ति निर्वर्त्य विकार्य प्राप्य निर्वर्त्यकर्म विवरणं दत्तं यदा कदाचित् वदना पठित्वा वदतु यदा कयाचित् क्रियाया किमपि नवीनं वस्तु उत्पद्यते तत् कर्म कथ्यते ओके निर्वर्त्यकर्म इति वदनेन क्रियाया कयाचित् क्रिया किमपि नूतनवस्तु उत्पद्यते अतः निर्वर्त्यं कर्म इति वदन्ति अत्र प्रकृतिविकृतिभावः स्पष्टः न भवति केवलं नूतननिर्माणं मुख्यं भवति न अवगतं भगिनि अत्र प्रकृतिविकृति अत्र क्रियाया पूर्वम् अविद्यमानः कुम्भः परन्तु अत्र नूतन वस्तु न उत्पद्यते उक्तं परन्तु अधुना अत्र क्रिया पूर्वम् अविद्यमानः न किं कुत्र उक्तं नूतन
नूतनवस्तु न उत्पद्यते, नवीनं वस्तु उत्पद्यते, उत्पद्यते न उत्पद्यते। ओके, अत्र प्रकृतिविकृति अर्थं किं भगिनि? अत्र प्रकृतिः विकृतिः इत्युक्ते तत्र इदानीं सुवर्णम् अस्ति खलु, सुवर्णं, तस्मात् यदा आभरणं जायते तदानीं प्रकृतिः अस्ति सुवर्णं, विकृतिः अस्ति आभरणम्। स्पष्टं न भवति, किम् अत्र न भवति? केवलं इत्युक्ते तत्र यदा तत्र सुवर्णम् अपि च आभरणं तत्र नूतनवस्तुनः निर्माणम् इति नास्ति खलु, सुवर्णम् आभरणम् इत्यत्र तत्र केवलं सुवर्णस्य एव विकारः अस्ति आभरणं खलु, सुवर्णस्य विकारः अस्ति आभरणम्, अतः तत्र विकार्यकर्म अस्ति। सुवर्णं स्वीकृत्य तस्य आभरणं यदा क्रियते तत्र किमपि नूतनम् अस्ति इति न, सुवर्णमेव तस्य भिन्न आकारः वर्तते आभरणं। परन्तु निवर्त्यकर्म इत्युक्ते तादृशकर्म यत्र नूतनस्य वस्तुनः निर्माणं भवति। यथा इदानीं मृत्तिका वर्तते, मृत्तिकायाः उपरि किमपि कार्यं क्रियते चेत् तदानीं घटस्य निर्माणं भवति, घटः जायते। घटः यदा घटं वयं पश्यामः तदानीं तत्तु मृत्तिकारूपं नास्ति खलु, तत्र घटं वयं पश्यामः चेत् मृत्तिका अस्ति इति वयं सामान्यतया ज्ञातुं न शक्नुमः खलु। अत्र तत्र स्पष्टतया प्रकृतिविकृतिभावः न ज्ञायते, यतोहि मृत्तिकायाः नवीनं रूपम् अस्ति अत्र घटस्य, परन्तु स्वर्ण आभरणयोः तथा नास्ति, तत्र स्वर्णमेव आभरणरूपेण अस्ति इति स्पष्टतया ज्ञातुं शक्नुमः। मृत्तिकाघटे अपि अस्ति भगिनि, किमर्थं? मृत्तिकाघटे अपि मृत्तिकायाः स्वरूपं कथम् अस्ति, तद्वत् एव घटस्य स्वरूपम् अस्ति वा? नास्ति खलु। घटस्य स्वरूपं नास्ति। इदानीं मम पुरतः श्वेतः घटः अस्ति, तत्र मृत्तिकायाः स्वरूपे अस्ति वा घटः, श्वेतघटः? इत्युक्ते प्रकृतिविकृतिभावः स्पष्टतया न ज्ञायते तत्र, परन्तु परिवर्तनं जातं, प्रकृतिं स्वीकृत्य परिवर्तनं जातं, तत्र नूतनवस्तुनः निर्माणं जातं। पूर्वम् अविद्यमानः कुम्भः इदानीं नवीनरूपेण निष्पद्यते, इत्युक्ते पूर्वं मृत्तिका एव आसीत्, इदानीं नूतनरूपेण घटः निर्मितः, नवीनरूपेण, पूर्वं नासीत्। यद्यपि मृत्तिकायाः स्वरूपमेव, परन्तु साक्षात् न दृश्यते, साक्षात् न ज्ञायते। विकार्यकर्म यदा न, इदानीम् अन्य कोऽपि पठतु। धन्यवादः भगिनी, सम्यक्, समीचीनं। तर्हि तत्र कर्म इत्युक्ते प्रसङ्गप्राप्तम् इति कृत्वा अत्र दीयते। कर्मणि अण् इति सूत्रे कर्म इति शब्दः वर्तते खलु, तर्हि कर्म इति शब्दस्य अर्थः कः इति अत्र उच्यमानः अस्ति। तर्हि कर्म त्रिविधं, निवर्त्यं, विकार्यं, प्राप्यम् इति कर्म। तत्र निवर्त्यं कर्म किम् इति इदानीम् उक्तम्। इत्युक्ते तत्र यदा कयाचित् क्रियया किमपि नवीनं वस्तु उत्पद्यते, नूतनवस्तुनः निर्माणं, यस्य अस्तित्वं पूर्वं नासीत्, घटरूपेण मृत्तिकायाः अस्तित्वं पूर्वं नासीत्, इदानीं बहु किमपि क्रियते येन नूतनवस्तुनः निर्माणं, तत्र प्रकृतिविकृतिभावः स्पष्टः न दृश्यते, केवलं नूतनं किमपि अस्ति इति ज्ञायते। तर्हि क्रियया पूर्वम् अविद्यमानः घटः सर्वथा नवीनरूपेण निष्पद्यते। इदानीं मृत्तिका एव घटरूपेण आगतम् इति साक्षात् न ज्ञायते खलु, न ज्ञायते। घटस्य भिन्नभिन्न आकाराः भवन्ति, रूपाणि भवन्ति, तद् वयं पश्यामः चेत् तत्र मृत्तिका एव अस्ति इति न ज्ञायते साक्षात्। अस्तु, नमस्कारः भगिनी, श्रूयते वा? आमां, नमस्कारः भगिनी। तत्र मम क्लेशः अस्ति, निवर्त्यते तत्र, अपि च तत्र विकार्यं
विकार्य इति न दृष्टम् इदानीं दृष्ट्वा अनन्तरम् इदानीं विकार्यकर्म न दृष्टम् परन्तु भवती यद् उक्तवती तत्र साक्षात् न दृश्यते घटे इति वदति परन्तु उपादानकर्म एव अस्ति किल तत्र मृत्तिका तत्र यथा वेदान्तम् आनयतु तत्र मेटीरियल् उपादानकर्म इत्युक्ते कः अर्थः उपादानकर्म मेटीरियल् कास् अस्ति यतोहि तत्र मृत्तिकातः एव घटः भवति सुवर्णः अत्र कास् इत्यस्य विषयः नास्ति भगिनि अत्र कर्म त्रिविधम् अस्ति निवर्त्यम् इति कर्म एकं कर्म तत्र किम् अस्ति इति चेत् रा मेटीरियल् अस्ति फिनिश् प्रोडक्ट् अस्ति फिनिश् प्रोडक्ट् दृष्ट्वा एतादृश रा मेटीरियल् तः एव निर्मितम् इति साक्षात् न ज्ञातुं शक्यते भवती जानाति मृत्तिकातः एव घटस्य निर्माणं जातम् इति कृत्वा भवती एवं वदति परन्तु यदि शिशुः अस्ति शिशोः पुरतः घटस्य स्थापनं करोति चेत् तर्हि शिशुः ज्ञातुं न शक्नोति यत् घटः मृत्तिकातः निर्मितः इति अस्तु पश्यामि तत्र श्वेतघटः अस्ति तत्र न ज्ञातुं शक्यते अस्तु पश्यामि महोदय न समाहिता अस्मि अस्तु पश्यामि तर्हि इदानीम् अग्रे अस्ति विकार्यं कर्म इति उमा भगिनी पठति वा श्रूयते वा विकार्यकर्म यदा कयाचित् क्रियया कस्यचित् विद्यमानस्य वस्तुनः मूलस्वरूपे परिवर्तनं भवति अथवा तस्य विनाशः क्रियते तत् विकार्यकर्म कथ्यते कर्म त्रिविधं दृश्यते विकार्यकर्म यदा कस्यचित् क्रियया कस्यचित् विद्यमानस्य वस्तुनः मूलस्वरूपे परिवर्तनं विकारः भवति ओके अथवा तस्य विनाशः क्रियते तत् विकार्यकर्म कथ्यते काण्डं लुनाति दण्डं हिनक्ति काष्ठं भस्म करोति तो मूलमेव विनाशः भवति अत्र विकार्यकर्म इति कथ्यते तदेव कथ्यते कस्यचित् क्रियया कस्यचित् विद्यमानस्य वस्तुनः मूलस्वरूपे परिवर्तनं तत् विकारः भवति ओके भवति अथवा तस्य विनाशः क्रियते तत् विकार्यकर्म इति उच्यते काण्डं लुनाति दण्डं हिनक्ति काष्ठं भस्म करोति प्राप्य करोति अग्रे पठामि वा न अग्रे न अत्र यदस्ति तद् वदतु ओके सो विकार्यकर्म अधुना विकार्यकर्म कर्मस्य लक्षणं कर्मणः विकार्यकर्मणः लक्षणम् उच्यते कस्यचित् क्रियया कस्यचित् वस्तुनः मूलस्वरूपे परिवर्तनं भवति तस्य विनाशः क्रियते तत् विकार्यकर्म इति कथ्यते मूलस्वरूपमेव विनाशः भवति काण्डं लुनाति दण्डं छिनति dam is not there now when it is broken then kastam bhasma karoti firewood becomes bhasma tadeva kastam bhasma karoti so मूलस्वरूप काष्ठं विनाशं भवति स्थाने भस्म भवति तदेव विकार्यकर्म इति कथ्यते समीचीनम् कृपया म्यूट् करोतु भगिनि तत्र प्रतिध्वनिः मम भगिनि म्यूट् इत्युक्ते तत्र
निर्वर्त्यकर्म इत्यत्र प्रकृति उच्छेद असम्भूतम् इति वदति। इत्युक्ते यद्वस्तु नवीनतया उत्पद्यते यत्र सामग्र्याः स्वरूपं पूर्णतया लुप्यते। इत्युक्ते मृत्तिकया घटं करोति, मृत्तिकायाः रूपं विनश्य नवीनः घटः निर्मितः। इदानीं मृत्तिकायाः स्वरूपं नास्ति तत्र घटे, मृत्तिकायाः यादृशस्वरूपं तादृशस्वरूपं नास्ति घटे। परन्तु विकार्यकर्म इत्यत्र किं भवति इति चेत् मूलवस्तु वर्तते, तस्य एव कश्चन विकारः, सुवर्णं वर्तते, तस्य विकारः अस्ति कुण्डलं। तत्र केवलं गुणान्तरम् उत्पद्यते, तत्र मूलस्वरूपं न नश्यति। मूलस्वरूपं सुवर्णस्य मूलस्वरूपं यदस्ति तद् इदानीमपि अस्ति कुण्डले खलु। इति कृत्वा तत्र प्रकृतिविकृतिभावः स्पष्टतया दृश्यते, परन्तु कुम्भे तादृशं नास्ति। मृत्तिकायाः यादृशस्वरूपं तादृशस्वरूपं नास्ति। अत्र नूतनपदार्थः निर्मितः अस्ति घटस्य निर्माणम् इत्यत्र इति भेदः वर्तते अनयोः। अपि च यथा कुत्रचित् सम्पूर्णतया यथा तत्र काष्ठं भस्मं करोति इत्यत्र काष्ठं भस्मीकरोति इत्यत्र काष्ठं यदस्ति तस्य नाशः, सम्पूर्णतया नाशः इति अपि विकार्यम्। डिफरेन्स् अत्र मूलतया तत्र सुवर्णं कुण्डलम् इति उदाहरणं वयं स्वीकुर्मः चेत् स्पष्टं भवति। तत्र प्रकृतिविकृतिभावः, प्रकृतिः अस्ति विकृतिः अस्ति। दण्डस्य विषये अपि, दण्डस्य यदा कर्तनं भवति तदानीमपि ये भागाः सन्ति ते अपि दण्डस्वरूपे एव सन्ति खलु। अतः दण्डः इति वयम् अवगन्तुं शक्नुमः। परन्तु घटस्य विषये तथा नास्ति इति विकार्यम् इति वदति। तदनन्तरं प्राप्यकर्म। घटस्य विषये घटं मृत्तिकया घटं करोति, सो मृत्तिका पूर्णरूपेण परिवर्तनं, मृत्तिकायाः स्वरूपे सम्पूर्णतया परिवर्तनं, सम्पूर्णपरिवर्तनम् अस्ति। अत्र काष्ठं भस्म करोति इति वदति चेत् तत्र क्लेशः अस्ति, इत्युक्ते तत्र काष्ठस्य स्वरूपं भिन्नं, यदा भस्मी भवति तदानीं स्वरूपं भिन्नम्। अतः अहं तद् उदाहरणम् अहं त्यजामि। तर्हि भगिनी तत्र नाशः भवति। घटस्य तु मृत्तिकायाः नाशः न भवति, अत्र तु नाशः भवति। भेदः अस्ति किल। किमस्ति? यदा मृत्तिकायाः वयं घटं निर्मायामः तत्र नाशः न भवति मृत्तिकायाः, परन्तु काष्ठतः यदा भस्मीकरणं कुर्मः तत्र नाशः भवति। परन्तु तत्र नाशः भवति, परन्तु दण्डं चिनति इत्यत्र नाशः न भवति खलु। कार्यद्वयं तत्र लिखितमस्ति किल। इति अस्ति तत्र। इत्युक्ते कुत्रचित् एतादृश नाशः अपि नाशः अपि भवति। नाशस्य उदाहरणं काष्ठं भस्म करोति इति। सामान्यतया प्रकृतिविकृतिभावः इत्युक्ते सुवर्णं कुण्डलम् इति अवगच्छामः चेत् पर्याप्तं, विकार्यं कर्म। ओके, इत्युक्ते अत्र अस्माकं मूलविषयः कर्म त्रिविधं किं तद् ज्ञातुमिति न, अत्र प्रसङ्गप्राप्तम् इति कृत्वा अत्र उक्तमस्ति। अग्रे अस्ति प्राप्यकर्म इति। किम् अत्र वंशी भगिनी पठितुमिच्छति वा? मया वंशी भगिनी क्षम्यतां भगिनि, शृणोमि एव, क्षम्यताम्। ओके, तर्हि उमा भगिनी पठितवती। पुष्पा भगिनी पठितुमिच्छति वा? आं भगिनि, पठतु। प्राप्यकर्म किमस्ति? एकक्षणम्, उमा भगिनी। एकः संशयः अत्र
न शृणोति भगिनि उच्चैः वदतु न श्रूयते ओके अस्य अस्तु प्राप्यकर्म वदति चेत् अस्य मृत्तिकया प्राप्यकर्म इति न पठितम् इदानीं पठामः no sorry it is no yes vikarya karma then another निर्वर्त्य कर्म इति चेत् कुण्डल स्वर्णं कुण्डलं भवति मीन्स् कुण्डले स्वर्णम् एव अस्ति सो स्वर्णं कुण्डलरूपे अस्ति सिमिलर्लि मृत्तिका कुम्भं करोति सो मृत्तिकया कुम्भं करोति चेत् मृत्तिका टोटलि परिवर्तनम् आगच्छति तत् परिवर्तनेन कुम्भः आगच्छति इति अस्ति इति एव उक्तं खलु इति एव अस्ति इत्युक्ते निर्वर्त्यम् इत्युक्ते प्रोडक्षन् विकार्यम् इत्युक्ते ट्रान्स्फार्मेशन् प्राप्यम् इत्युक्ते पर्सेप्शन् ओके पुष्पा भगिनी पठतु प्राप्यम् इति वदनेन पर्सेप्शन् या पठतु गिविङ्ग् गेटिङ्ग् इट् पठतु प्राप्यकर्मं यस्मिन् कर्मणि क्रिया न किमपि नवीनं वस्तु उत्पद्यते न च सस्य स्वरूपे किमपि विकृतत्वं परिवर्तनं जायते केवलं कर्ता स्वक्रियया तद् वस्तु प्राप्नोति संस्पर्शं करोति स्पर्श प्राप्य तु प्रस्पर्शः नास्ति तत् प्राप्यं कर्म कथ्यते वेदपठनेन वेदे किमपि परिवर्तनं न भवति ग्रामगमनेन ग्रामे कोऽपि विकारः न जायते केवलं ज्ञानद्वारा वेदस्य गमनद्वारा च ग्रामस्य प्राप्तिः भवति अस्तु अतः वेदः ग्रामः च प्राप्यं कर्म अस्ति प्राप्य तु obtain अत्र प्राप्य इत्यस्य अर्थद्वयं भवितुम् अर्हति यथा तत्र प्राप्नोति इत्युक्ते रीच् इत्यस्मिन् अर्थे भवितुम् अर्हति अथवा पर्सेप्शन् इति अपि भवितुम् अर्हति अस्तु यस्मिन् कर्मणि तत्तु अत्र प्राप्यकर्म इति वदनेन कोऽपि एतत् कर्मं करोति किमपि नवीनवस्तु उत्पद्यते क्षम्यतां न च तस्य स्वरूपे किमपि विकृतत्वं परिवर्तनं तत्तु परिवर्तनम् अपि नास्ति उत्पद्यम् अपि नास्ति इत्युक्ते एकक्षणं यत् कर्म निर्वर्त्यमपि नास्ति विकार्यमपि नास्ति तत् कर्म प्राप्यकर्म कर्म नास्ति न किं वद अगेन् न यद् कर्म निर्वर्त्यं नास्ति विकार्यं नास्ति तद् प्राप्यम् अस्तु निर्वर्त्यं नास्ति परिवर्तनं नास्ति तत्तु प्राप्यकर्म अस्तु तत्तु संस्पर्शः करोति तत्तु कर्ता स्वक्रियया प्राप्नोति संस्पर्शं करोति तत् प्राप्यकर्म कथ्यते तदेव प्राप्यकर्मः संस्पर्शं भगिनी पुनः पठनस्य आवश्यकता नास्ति स्वशब्दैः वदतु भवती सर्वदा पुनः पठति स्वशब्दैः वदतु तेन सर्वेषां बोधः भवेत्
अस्तु अस्तु वेदे वेदं पठनेन अत्र कोऽपि वेदे कोऽपि न परिवर्तनं भवति गमनेन गम्येन सेम् मीनिङ्ग् रैट् गम्येन इति वा न गमनेन इति एव वदतु ग्रामगम्येन इति न ग्रामगमनेन कोऽपि विकारः न भवति ग्रामे केवलं वेदस्य ज्ञानद्वारा ज्ञानं प्राप्नोति गमनद्वारा ग्रामस्य कथं दृश्यते इति विषयं प्राप्नोति तदेव आगच्छति किमपि न प्राप्नोति परिवर्तनं नास्ति उत्पन्नं नास्ति ओके अस्तु धन्यवादः सम्यक् धन्यवादः तर्हि अत्र प्राप्यकर्म इत्युक्ते यथा पूर्वं निर्वर्त्यमपि नास्ति नूतनवस्तुनः निर्माणमपि नास्ति अत्र मूलवस्तुनः स्वभावस्य परिवर्तनमपि नास्ति अत्र केवलं तत्र किमपि तत्र कर्म जायते यत्र कश्चन अनुभवः अस्ति अथवा प्राप्तिः अस्ति तदेव प्राप्यकर्म अनुभवः इत्युक्ते ज्ञानद्वारा या अनुभूतिः अथवा ग्रामगमनेन यः अनुभवः अथवा प्राप्तिः इति एव अत्र प्राप्यकर्म इति वदामः अस्तु तर्हि अत्र कर्मणि अण् इत्यत्र कर्म इत्युक्ते एतादृशकर्म निर्वर्त्यं वा भवतु विकार्यं वा भवतु प्राप्यं वा भवतु ओके तर्हि इदानीं सूत्रं प्रति गच्छामः तत्र किमस्ति अनिमा भगिनी पठतु सर्वत्र कर्मण्यन् उपपदे धातोरन् प्रत्ययो भवति कर्मणि अण् उपपदे इति न सम्यक्तया पठतु कर्मणि सर्वत्र कर्मण्युपपदे धातोरन् प्रत्ययो भवति इत्युक्ते कर्मणि उपपदे यदा उपपदं कर्म अस्ति तस्मिन् समये धातोः अन् प्रत्ययः भवति इति निर्वर्त्यं तावत् अत्र उदाहरणं दत्तमस्ति कुम्भकारः नगरकारः विकार्यम् इत्यत्र उदाहरणमस्ति काण्डलावः कट्टर् आफ् स्टाक्स् आर् रीड्स् काण्डः इत्युक्ते स्टाक् लावः इत्युक्ते कट्टर् शरलावः कट्टर् आफ् एरो ग्रास् अथवा रीड्स् शरः अ टैप् आफ् रीड् used for arrows इति प्राप्यम् इत्यत्र उदाहरणमस्ति वेदाध्यायः a chanter or studier of the Vedas चर्चापारः one who has crossed or mastered a debate or discussion अत्र निर्वर्त्यम् इति यदा उक्तं कुम्भं करोति यः कुम्भकारः वयं पूर्वमेव दृष्टवन्तः नगरं करोति यः नगरकारः तत्र तत् उत्पद्यमानस्य विषये एव अस्माकं मुख्यता अस्ति अतः तत्र निर्वर्त्यं कार्यमस्ति कुम्भम् इति कर्म नगरम् इति कर्म तत्र कृ धातुः अस्ति तेन सह अण् प्रत्ययः युज्यते अतः कुम्भकारः नगरकारः विकार्यम् इत्यत्र यत्र किञ्चित् विकारमेव भवति इत्युक्ते काण्डम् अथवा शरः काण्डः अथवा शरः तस्य कर्मरूपं काण्डम् अथवा शरम् इति भवति तत्र लावः लू इति वा लू इति धातुः तेन सह अण् प्रत्ययः भवति
प्राप्यम् इत्युक्ते यदा नवीनं किमपि न उत्पद्यते अपि च परिवर्तनं किमपि जायते इति तस्मिन् समये प्राप्यम् इति कर्म। तत्र वेदः इति परिवर्तनं जायते वा न जायते वा? न जायते। वेदः अपि अथवा चर्चा इति तत् कर्मरूपेण वयम् इदानीं स्वीकुर्मः। तदा अध्यायः कः धातुः अस्ति? अधियोगः इ वा? आमाम्, अधियोगः इयोगः अण् धातुः भवति। चर्चापारः इत्यत्र चर्चा इति उपपदं। पारः किम् अस्ति भगिनि? पारः अत्र पृ इति धातुः। पृ इति धातुः, तेन सह अण् प्रत्ययः भवति चेत् चर्चापारः इति रूपं प्राप्नुमः। कुम्भकारः इत्यत्र कुम्भ इति शब्दः विकार्यं निर्वर्त्यं कर्म। कुम्भ विकार्यम् इत्यत्र काण्डः इति तत्र विकार्यं कर्म। वेदाध्ययनम् इत्यत्र वेदस्य पठनं इति स्पष्टं दृश्यते खलु? ओके, अग्रे पठतु। ग्रामं गच्छति, आदित्यं पश्यति, हिमवन्तं शृणोति इत्यत्र न भवति अनभिधानात्। तत्र अस्माकं शास्त्रे तादृशः शब्दः नास्ति, अतः तस्य प्रयोगः मा भवतु इति। कर्मणि उपपदे इत्युक्ते ग्रामगः, ग्रामयोगः गम् धातुः, ग्रामयोगः गम् योगः अण् प्रत्ययः। ग्रामगामः इति रूपं नास्ति। आदित्यदर्शः इति रूपं नास्ति। हिमवत् श्रूयोगः, हिमवत् श्रू इत्यस्य किं भवति तत्र? हिमवत् सारः इति वा? तथा किमपि सारः इति किमपि तथा न भवति इति अस्ति। अनभिधानात् इति प्रसिद्धं नास्ति। इत्युक्ते अनभिधानम् इति किमर्थं वदति इति चेत् सर्वत्र समासः भवति इति नास्ति। तत्र शिष्टप्रयोगः अस्ति चेदेव भवति इति स्मर्तव्यम्। इतोपि उदाहरणं तत्र अस्ति। शीली कामी भक्ष्याचरिभ्यो नः। किमस्ति? पूर्वपदप्रकृतिस्त्वरत्। तद् न स्थापितं खलु, अग्रिमसप्ताहे स्थापयिष्यामि। तत् त्यक्तम् इत्युक्ते शीलिकामि भक्ष्यचरिभ्यः नः, तद् न त्यक्तं। तत् किमर्थं त्यक्तम् इति न जाने। ओके, तत् स्थापयिष्यामि। ओके, इतोपि तत्र अस्ति खलु इक्षिक्षमिभ्यां चेति वक्तव्यमिति। ओके, तत् स्थापयिष्यामि अग्रिमसप्ताहे। अस्तु, अत्र कर्मणि अण् इति सूत्रं बहु प्रसिद्धं सूत्रमस्ति। उभयपदसमासस्य उदाहरणम् इति वयं पृच्छामः चेत् सर्वदा अस्यैव उदाहरणं दीयते। कुम्भं करोति इति कुम्भकारः, नगरं करोति इति नगरकारः, काण्डं लुनाति इति काण्डलावः, नगरं लुनाति इति नगरलावः, वेदम् अधीते इति वेदाध्यायः, चर्चां पारयति इति चर्चापारः इति। एवं रीत्या तत्र वृत्तिः भवति। तदपि अहं स्थापयिष्यामि अग्रिमसप्ताहे। ओके, धन्यवादः। तर्हि धन्यवादः भगिनी। तर्हि इदानीं विजयलक्ष्मी भगिनी।
वा मश्च त्वे स्पर्धायां शब्दे च वे तन्तु सन्ताने मां माने इत्येतेभ्यः कर्मण्युपपदे अण् प्रत्ययः भवति क प्रत्ययस्य अपवादः अत्र त्रीणि सन्ति खलु त्रयः धातवः वे वे अपि च मां किं भवति वे स्पर्धायाम् इति अर्थः वे तन्तुसन्ताने अपि च मां माने इति एतेभ्यः धातुभ्यः कर्मणि उपपदे सति अण् प्रत्ययः भवति न तु कप् प्रत्ययः कप् प्रत्ययस्य अपवादः उदाहरणानि सन्ति स्वर्गह्वायः one who calls upon heaven or one who invokes the celestial realm tantuvayah weaver dhanyamayah a grain measurer one who measures out corn or grain अत्र पूर्वं यत् वयं दृष्टवन्तः केचन आकारान्तधातुभ्यः कप् प्रत्ययः अभवत् विधीयते अत्र आकारान्तधातु तु नास्ति इत्युक्ते आर्धधातुकप्रक्रियायाम् एजन्तधातवः आकारान्तः भवन्ति आदेश उपदेश शिति सत्यं परन्तु अत्र एकारान्तधातु ह्वे वे ह्वे ह्वे इति एकारान्तधातुः अस्ति खलु यकारः अपगच्छति वा आमामाम् अवश्यम् अस्तु अस्तु अतः तत्र ञकारः उभयपदित्वं सूचयति सत्यं सत्यम् अतः एकारान्तधातुभ्यः यद् आदेशे किं भगिनी सूत्रम् आदेश उपदेश शिति यथा ध्यायति इत्र तत्र अपि आकारान्तः भवति खलु ददाति न तत्तु सार्धधातुकप्रक्रिया अस्ति आर्धधातुकप्रक्रियायां यथा इत्र इति किमस्ति ह्वे इति ह्वा इति भवति यथा अत्र स्वर्गह्वायः ह्वा अस्तु अस्तु अतः आकारान्तम् अन्तिमस्वरूपं तु आकारान्तं भवति इति कृत्वा क प्रत्ययः न भवति अपि च तस्य स्थाने कर्मणि उपपदे सति अण् प्रत्ययः एव विधीयते अतः स्वर्ग इति स्वर्गं ह्वेयति इति अर्थे भगिनी ह्वायति स्वर्गं हायति इति अर्थे स्वर्ग ह्वयति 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 आह्वयति आह्वयति आ उपसर्गः सर्वदा आह्वयति इत्युक्ते कालिङ्ग् अपान् द स्वर्ग स्वर्गम् आह्वयति आ इति नास्ति अत्र ह्वयति स्वर्गं ह्वयति अथवा ह्वयते ह्वयति अथवा ह्वयते अस्तु स्वर्गं ह्वयते इति अर्थे अत्र स्वर्गम् इति कर्मणि अस्ति कर्मणि पदम् अतः तस्य उपपदसंज्ञा भवति अतः स्वर्ग ह्वायः इति स्वर्ग ह्वे योगः अण् तत्र स्वर्ग ह्वायः इति अन्तिमरूपं सिद्ध्यति अपि च तन्तु इति उपपदे सति वे धातोः वयति इति खलु वयति वे धातोः वायः तन्तुवायः इति रूपं सिद्ध्यति अण् उपपदे कर्मणि उपपदे सति अण् प्रत्ययः भवति तन्तुवायः इति रूपं सिद्ध्यति एवमेव माने मेजर्मेण्ट् इत्यर्थे धान्यमायः धान्य इत्युक्ते धनं धान्यं
ग्रेन्स् तस्य मेजर्मेण्ट् करोति धान्यं माय इत्यस्य कर्तरीरूपं किं भगिनि मायते इति वा मीयते वा धान्यं मीयते भगिनि न श्रूयते क्षम्यतां तत्र माति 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 इति अस्ति अनन्तरं मीयते इति अस्ति माङ्माने इत्यत्र मीयते इत्यपि अस्ति कर्तरि लट् इत्युक्ते मिमीते मिमीते माङ्माने मिमीते मिमीते माति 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 मिमीते अस्ति अतः धान्यं मिमीते इति अर्थे धान्यमायः इति रूपं सिद्ध्यति अत्रापि अण् प्रत्ययः माङ् धातुतः अथवा मायते इति अपि अस्ति मिमीते मायते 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 इति कर्मणि रूपं वा न कर्तरि एव आम् मायते तावदेव अग्रे पठामि वा भगिनि इत्युक्ते अत्र स्वर्गयोगः ह्वे इत्यस्य ह्वा इति भवति आकारः ह्वा योगः अण् प्रत्यये तत्र ह्वा इत्यस्य किमस्ति तत्र युक् इति आगमः भवति आतो युक् चिन् कृतोः इत्यनेन अकारान्तस्य अङ्गस्य चिनीकृति इति निति युक् आगमः भवति अतः एव ह्वायः तन्तुवायः धान्यमायः इति रूपाणि ओ अस्तु केन सूत्रेण भगिनि 7333 यकारः आतो युक् चिन् कृतेः आतो युक् चिन् कृतेः इत्यनेन युक् आगमः भवति अतः एव या इति श्रूयते अस्तु ओके तद् सूत्रं स्थापनीयं वा अत्र मया न स्थापितं दायकः धायकः अस्तु भगिनी स्थापयति चेत् सम्यक् भवति युक् इति कुतः आगतः यकारः कुतः आगच्छति इति वस्तुतः भ्रमः तु न अभवत् एव परन्तु अस्तु ओके मया स्थापितम् इदानीं सूत्रमपि स्थापितं तत्र कुतः आगच्छति तत्र आदेश उपदेशशिति इत्यपि स्थापनीयं वा किं भगिनि आदेश उपदेशे तदपि स्थापनीयं वा वदन्तु स्थापयतु भगिनि प्रसिद्धमेव खलु अस्तु स्थापयामि ओके तत् सूत्रद्वयं स्थापयामि ओके तावदेव अत्र अस्ति अत्र कोऽपि प्रश्नः अस्ति वा वामश्च इति अस्ति सूत्रं तदर्थम् अत्र सर्वत्र स्वर्गह्वायः तन्तुवायः धान्यमायः इति रूपाणि ओके अत्र स्थगनं कुर्मः अत्रापि कर्मणि इति उपपदे इति अस्ति अत्र स्वर्गम् इत्युक्ते अत्र विग्रहवाक्यं वृत्तिवाक्यमपि स्थापयामि चेत् सम्यक् भवति इति मन्ये तदपि स्थापयामि अग्रिमसप्ताहे इत्युक्ते अत्र कः क्लेशः इत्युक्ते कृदन्तप्रकरणस्य अध्ययनमिति तु विशिष्टवार्ता अस्ति इत्युक्ते तदर्थं सङ्घर्षः करणीयः अत्र अस्माकम् उपोधसमासः इति विषयः इति कृत्वा यावत् शक्यं मया स्थापितम् अस्ति अस्तु तर्हि अत्र स्थगनं कुर्मः धन्यवादः नमस्कारः
धन्यवादः भगिनी। धन्यवादः भगिनी, नमस्कारः। नमस्कारः। भगिनी। धन्यवादः, नमस्कारः। धन्यवादः भगिनी, नमस्कारः। धन्यवादः, नमस्कारः।